राहुर्मन्दः कविर्जीवो बुधो भौमः शशी रविः। कालसृष्टिस्थितिर्विश्वं स्थावरं जङ्गमं जगत्। भूरापोऽग्निर्मरुद्व्योमाहङ्कृतिः प्रकृतिः पुमान्। ब्रह्मा विष्णुः शिवो रुद्र ईशः शक्तिः सदाशिवः। त्रिदशाः पितरः सिद्धा यक्षा रक्षांसि किन्नराः। सिद्धविद्याधरा भूता मनुष्याः पशवः खगाः। समुद्रा सरितः शैला भूतं भव्यं भवोद्भवः। साङ्ख्यं पातञ्जलं योगं पुराणानि श्रुतिस्मृतिः। वेदाङ्गानि सदाचारो मीमांसा न्यायविस्तरः। आयुर्वेदो धनुर्वेदो गान्धर्वं काव्यनाटकम्। वैखानसं भागवतं मानुषं पाञ्चरात्रकं। शैवं पाशुपतं काला मुखं भैरवशासनं। शाक्तौ वैनायकौ सौरं जैनमाश्रतसंहिता। सदसद्व्यक्तमव्यक्तौ सचेतनमचेतनं। बन्धो मोक्षः सुखं भोगो योगः सत्यमणुर्महान्। स्वस्ति हुं फट् स्वधा स्वाहा सौषट् वौषट् वषण्णमः। ज्ञानं विज्ञानमानन्दो बोधः संवित्समोऽसमः। एक एकाक्षराधार एकाक्षरपरायणः। एकाग्रधीरेकवीर एकोनेकस्वरूपधृक्। द्विरूपो द्विभुजो द्व्यक्षो द्विरदो द्वीपरक्षकः। द्वैमातुरो द्विवदनो द्वन्द्वहीनो द्वयातिगः। त्रिधामा त्रिकरस्त्रेता त्रिवर्गफलदायकः। त्रिगुणात्मा त्रिलोकादिस्त्रिशक्तिशस्त्रिलोचनः। चतुर्विधवचो वृत्ति परिवृत्तिप्रवर्तकः। चतुर्बाहुश्चतुर्दन्तश्चतुरात्मा चतुर्भुजः। चतुर्विधोपायमयश्चतुर्वर्णाश्रमाश्रयः। चतुर्थी पूजनप्रीतश्चतुर्थी तिथिसम्भवः। पञ्चाक्षरात्मा पञ्चात्मा पञ्चास्यः पञ्चकृत्तमः। पञ्चाधारः पञ्चवर्णः पञ्चाक्षरपरायणः। पञ्चतालः पञ्चकरः पञ्चप्रणवमातृकः। पञ्चब्रह्ममयस्फूर्तिः पञ्चावरणवारितः। पञ्चभक्ष्यप्रियः पञ्चबाणः पञ्चशिखात्मकः। षट्कोणपीठिः षट्चक्रधामा षड्ग्रन्थिभेदकः। षडङ्गध्वान्तविध्वंसी षडङ्गुलमहारदः। षण्मुखः षण्मुखभ्राता षट्शक्तिपरिवारितः। षड्वैरिवर्गविध्वंसी षडूर्मीभयभञ्जनः। षट्तर्कदूरिः षट्कर्मा षड्गुणिः षड्रसाश्रयः। सप्तपातालचरणः सप्तद्वीपोरुमण्डलः। सप्तस्वर्लोकमुकुटः सप्तसप्तिवरप्रदः। सप्ताङ्गराज्यसुखदः सप्तर्षिगणवन्दितः।